हेराम्बासुरपूजितो गुणमयो लम्बोदराश्रीयुतो श्रीशूण्डो गजकर्णको गजमुखो गम्भीरविद्यो गुणी गौर्यापुत्रगणेश्वरो हरसुतो गोविन्दपूजाकृतो यात्रा जन्म विवाह यज्ञसमये ऊर्जात् सदा मङ्गलम् मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलायस्तनो हरिः खरवं स्थूलतरङ्गजेन्द्रवदनं लम्बोदरं सुन्दरं विघ्नेशं मधुगन्धलब्धमधुपा व्यालोलगण्डस्थलं दन्ताघातविदारिताहितजनं सिन्दूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदां कामदाम् हेराम्बासुरपूजितो गुणमयो लम्बोदराश्रीयुतो श्रीशूण्डो गजकर्णको गजमुखो गम्भीरविद्यो गुणी गौर्यापुत्रगणेश्वरो हरसुतो गोविन्दपूजाकृतो यात्रा जन्म विवाह यज्ञसमये ऊर्जात् सदा मङ्गलं तत्रैव गङ्गा यमुना च तत्र गोदावरी सिन्धु सरस्वती सर्वाणि तीर्थानि वसन्ति यत्र चितोदारकथा प्रसङ्गः यं शैवासमुपासते शिव इति ब्रह्मेति वेदान्तिनो बौद्धा बोधयते प्रमाणपटवः करतेति नैयायिका अरहरनीत्यथ जैन शासनरता करमेति मीमांसका सोऽयं वो विदधातु वाञ्छितफलं त्रैलोक्यनाथो हरिः त्रैलोक्यनाथो हरिः। युधिष्ठिर उवाच वन्दे विष्णुं प्रभुं साक्षान् लोकत्रय सुखप्रदं विश्वेशं विश्वकर्तारं पुराणं पुरुषोत्तमं पृच्छामि देवदेवेश संशयोऽस्ति महान् मम लोकानां तु हितार्थाय पापानां च क्षयाय च मार्गशीर्षे सिते पक्षे किं नाम एकादशी भवेत् कीदृशश्च विधिस्तस्याः को देवतस्तत्र पूज्यते एतदा चक्ष्व मे स्वामिन् विस्तरेण यथा तथं। श्रीकृष्ण उवाच सम्यक् पृष्टं त्वया राजन् साधुते विपुलं यशः कथयिष्यामि राजेन्द्र हरिवासरमुत्तमम् उत्पन्ना शासिते पक्षे द्वादशी मम वल्लभा मार्गशीर्षे समुत्पन्ना मम देहान्नराधिपा सुरासुरवधार्थाय प्रख्याताः मम वल्लभा कथितासा मयाश्चैव त्वदग्रे राजन् सत्तमः पूर्वमेकादशी राजैस्त्रैलोक्ये सचराचरे मार्गशीर्षे सिते पक्षे चोत्पत्तिरिति नामतः अतः परं प्रवक्ष्यामि मार्गे शीर्षसितां तथा मोक्षदां नातिविख्यातां सर्वपापहरां पराम् एवं दामोदरं तस्यां पूजयेत् च प्रयत्नतः तुलस्याः मञ्जरीभिश्च धूपदीपैर्मनोरमैः शृणु राजेन्द्र वक्ष्यामि कथां पौराणिकीं शुभां यस्याः श्रवणमात्रेण वाजपेयफलं भवेत् अधोगतिं
गता ये वे पितृमातृसुतादयः अस्याः पुण्यप्रभावेन स्वर्गं याति न संशयः एतस्मात् कारणाद् राजन् महिंसां मानं शृण्वत्वतत चम्पके नगरे रम्ये वैष्णव्यै सुविभूषिते वैखानसिते राजर्षपुत्रवत् आलयन् प्रवज्रयाम् द्विजाश्चन्याः संस्तत्र चतुर्वेदपरायणा एवं स्वराज्यं कुर्वाणो रात्रौ तु स्वप्नमध्यतः ददर्श जनकं स्वं तु अधोयो निगतं नृपः एवं दृष्ट्वा तु तं तत्र विस्मयोत्फुल्ललोचना कथयामास वृत्तान्तं द्विजाग्रे स्वप्न संभवं राजोवाच मया तु स्वपिता दृष्टो नरकं पतितो द्विजा तारस्वेति मां ताता अधोयो निगतं सुतम् इति ब्रुवाणश्च तदा मया दृष्टः पिता स्वयं तदा प्रभृति भो विप्रान्नाहं सर्व लभाम्यहो एतद् राज्यं मम महिला सह्य सम्मुखं तथा अश्वागजारथांश्चैव न मां रोचान्ति सर्वथा न कोशोऽपि सुखायेति न किञ्चित् सुखदं मम न सुता मह्यं रोचन्ते द्विजसत्तमाः किं करोमि क्व गच्छामि शरीरं मे तु दह्यते दानं व्रतं तपो योगो येनैव मम पूर्वजाः मोक्षमायान्ति विप्रेन्द्रास्तद्देव कथयन्तु मे किं तेन जीविता लोके सुपुत्रे बलीयसा पिता तु यस्य नरके तस्य जन्म निरर्थकम् ब्राह्मणाः ऊचुः पर्वतस्य मुनेरत्र आश्रमो निकटे निप गम्यतां राजशार्दूलभूतं भव्यं विजानतः तेषां श्रुत्वा ततो वाक्यं विष्णोराजसत्तमः जगाम तत्र यत्रासो आश्रमे पर्वतो मुनिः ब्राह्मणैर्वैष्ठितैः शान्तैः प्रजाभिश्च समन्ततः आश्रमो विपुलस्तस्य मुनिभिश्चन्निसेवितः ऋग्वेदिभिर्याजुःखैश्च सामाथर्वणकोविदैः वेष्टितो मुनिभिस्तत्र द्वितीय इव पद्मजः दृष्ट्वा तं मुनिशार्दूलं राजा वैखानसस्तदा जगाम चावनिं मूर्ध्ना दण्डवत् प्रणनाम च पप्रक्षकुशलं तस्यास्तप्तस्वङ्गेष्वसौ मुनिः राज्ये निष्कण्टकत्वं च राजसौख्यसमन्वितम् राजोवाच तव प्रसादात् भो विप्र कुशलं मेऽङ्ग सप्तके विभेक्ष्वनुकूलेषु कश्चिद् विघ्न उपस्थितः एतन्मे संशयं ब्रह्मन् पृष्टस्त्वां च समागतः एवं श्रुत्वा नृपवचः पर्वतो मुनिसत्तमः ध्यानस्ते विततेन्नोषौ भूतं भव्यं व्यचिन्तयन् मुहूर्तमेकं ध्यात्वा च प्रत्युवाच निपोत्तमम् मुनिरुवाच जानेऽहं तव राजेन्द्र पितुः पापं विकर्मणः पूर्वजन्मनि ते पित्रो सपत्नी कृतद्वेषतः कामा सवर्तनेन चैकस्या ऋतुभङ्गकृतः स्त्रियाः त्राहि देहीति जल्पन्त्यान् ऋतुदानं नराधिप तेन वै तव पित्रा तु न दत्तो ऋतुराग्रहात् कर्मणा तेन सततं नरके पतितो ह्यहम् राजोवाच केन व्रतेन दानेन मोक्षस्तस्य भवेन्मुने निर्यात्
पापसंयुक्तास्तन्म मा चक्ष्वपृक्षतः। मुनिरुवाच मार्गशीर्षे सिते पक्षे मोक्षानाम्नि हरेस्तिथिः। सर्वैस्तु तद्व्रतं कृत्वा पित्रे पुण्यं प्रदीयताम्। तस्याः पुण्यप्रभावेन मोक्षस्तस्य भविष्यतिः। मुनेर्वाक्यं ततः श्रुत्वा नृपः स्वगृहमागतः। आग्रहाय नीति शुक्ला प्राप्ता भरतसत्तमा। अन्तः पुरचरैः सर्वैः पुत्रैर्दारैस्तथा नृपः। व्रतं कृत्वा विधानेन पुण्यं दत्त्वा नृपाय तत्। तस्मिन् दत्ते महापुण्ये पुष्पवृष्टिर्भूद्दिवः। वैखान सपिता तेन गतः स्वर्गं स्तुतो गणैः। राजा राजानमन्तरिक्षाच्च शुद्धां गिरमभासत। स्वस्त्यस्तु ते पुत्र संयुक्तुत्वा स त्रिदिवङ्गतः। एवं यः कुरुते राजन् मोक्षदैकादशीमिमाम्। तस्य पापं क्षयं याति मृतो मोक्षमवाप्नुयात्। नातः परतरा काचिन् मोक्षदा विमला शुभा। पुण्य संख्या तु तं तेषां वै न जानेऽहं तु यैः कृता। चिन्तामणि समाहिसा स्वर्गमोक्षप्रदायिनी। जय जय श्री ब्रह्मांड पुराणे मार्गशीर्षे शुक्लैकादशी व्रतं माहात्म्यं नारायणार्पणमस्तु। माटी मिथिला के YouTube चैनल पर आप सभी का स्वागत है। इस पेज को लाइक, सब्सक्राइब और कमेंट जरूर करें। धन्यवाद। मंगलम भगवान विष्णु मंगलम गरुडध्वजः मंगलम पुंडरीकाक्षः मंगलायस्तनो हरिः। खरवं स्थूलतरङ्गजेन्द्रवदनं लम्बोदरं सुन्दरं विघ्नेशं मधुगन्धलब्धमधुपाव्यालोलगण्डस्थलं। दन्ताघातविदारिताहितजनं सिन्दूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदां कामदाम्।